श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्री पादुका सहस्रम संचार पद्धतिः एकादशी। पदस्पृशा रङ्गपतिर्भवत्या विचक्रमे विश्वमिदं क्षणेन तदस्य मन्ये मणिपादरक्षे त्वयैव विख्यातमुरुक्रमत्वम् सञ्चारयन्ती पदमन्वतिष्ठः सहायकृत्यं मणिपादरक्षे मातस्त्वमेका मनुवंशगोप्तुः गोपायतो गौतमधर्मधारान् त्वत्तस्त्रिविष्टपचरान् असपत्न आरुह्य तार्क्ष्यमवरुह्य च तत्क्षणेन शुद्धान्तभूमिषु पुनर्मणिपादरक्षे विश्राम्यति त्वयि विहार वशेन शौरिः विक्रम्य भूमिमखिलां बलिना प्रदिष्टान् देवे पदावनि दिवं परिमातु कामे आसीददो दिनकरस्य करोपतापात् संरक्षितुं पदसरोजम् उपर्यभूस्त्वम् त्वत्सङ्गमान्ननुसकृत् विधि सम्प्रयुक्ता शुद्धिं परामधिजगाम शिवत्वहेतुम् रङ्गादिराजपदरक्षिणि कीदृशीत्सा गङ्गा बभूव भवदीय कथागतेन वृद्धिं गवां जनयितुं भजता विहारान् कृष्णेन रङ्गरसिकेन कृताश्रयायाः सञ्चारतस्तव तदा मणिपादरक्षे बृन्दावनं सपति नन्दनतुल्यमासीत् मातस्त्रयीमयतया चरणप्रमाणे द्वे विक्रमेषु विविधेषु सहायभूते नाथस्य साधु परिरक्षणकर्मणि त्वं दुष्कृद्विनाशन दशासु विहङ्गराजः पादावनि क्वचन विक्रमणे भुजानां पञ्चायुधीकररुहै भजते विकल्पम् नित्यं त्वमेव नियता पदयोर्मुरारेः तेनासि नूनमविकल्प समाधियोग्या अक्षेत्रविद्भिरधिगन्तुम् अशक्य वृत्तिः मातस्त्वया निरवधिर्निधिरप्रमेयः हृद्यान्तरेषु चरणावनिरङ्गसङ्गी वात्सल्यनिघ्नमनसा जनसात्कृतोऽसौ सम्पद्यते समुचितं क्रममाश्रयन्त्या सद्वर्त्मना भगवतोऽपि गतिर्भवत्या ईष्टे पदावनि पुनः क इवेतरेषां व्यावर्तनस्य विषमादपदप्रचारात् रङ्गेशवरेण सह लास्य विशेषभाजः लीलोचितेषु तव रत्न शिलातलेषु मध्ये स्थितानि कतिचिन्मणिपादरक्षे सभ्यान् विशेषमनुयोक्तुम् इति प्रतीमः नित्यं पदावनि निवेश्य पदं भवत्यां निष्पन्दकल्पपरिमेय परिच्छदानि शृङ्गारशीतलतराणि भवन्ति काले रङ्गेश्वरस्य ललितानि गतागतानि
भोगार्चनानि कृतिभिः परिकल्पितानि प्रीत्यैव रङ्गनृपति परिपद्यमानः पश्यत्सु नित्यमितरेषु परिच्छदेषु प्रत्यासनं भजति काञ्चन पादुके त्वाम् अन्तस्तृतीयनयनै स्वयमुत्तमाङ्गैः आविर्भविष्यततिरिक्त मुकाम्बुजैर्वा न्यस्यन्ति रङ्गरसिकस्य विहारकाले वारक्रमेण कृतिनो मणिपादुके त्वाम् रङ्गेश्वरे समधिरूढ विहङ्गराजे मातङ्गराजविधृता मणिपादुके त्वाम् अन्वासते विधृतचारुसितातपत्राः स्वर्गौकसुभगचामर लोलहस्ताः विष्णो पदं गतिवशात् अपरित्यजन्तीं लोकेषु नित्यविषमेषु समप्रचाराम् अन्वेतुमर्हति धृताम् अखिलैः सुरेन्द्रैः गङ्गा कथं नु गरुडध्वज पादुके त्वाम् दीक्षामपेक्ष्य धनुजेन्द्र गृहं प्रयातुः गुप्तै गवां विहरतो वहतश्च दूत्यम् तत्तादृशानि चरणावनिरङ्गभर्तुः त्वत्सङ्गमेन सुभगानि विचेष्टितानि निर्व्यज्यमान लयप्रतिम्ना निर्यन्त्रणेन निजसञ्चरणक्रमेण मृद्धासि रङ्गनृपतेर्मणिपादुके त्वं दुःखात्मकान् परिणमताम् दुरितप्ररोहान् नित्यं ययेव जगतो मणिपादरक्षे सत्तास्थितिप्रयतनेषु परं निदानम् सोऽपि स्वतन्त्रचरितस्त्वदधीनवृत्तिः का वा कथा तदितरेषु मितं पचेषु निर्विष्टनागशयनेन परेण पुंसां न्यस्ते पदे त्वयि पदावनि लोकहेतोः स्वर्गौकसां त्वदनुधावन तत्पराणां सद्यः पदानि विपदाम् अपदं भवन्ति